सर्वकार्येषु सर्वदा। भारतम जयतु संस्कृतम एपी संस्कृत स्टडीज यूट्यूब चैनल को समस्त को स्वागतम। श्रद्धेय छात्र छात्री माने आज आम मैंने आउ एक नूतन अध्याय अवतीर्ण होइछे। आज आम मैंने परीक्षा उपयोगी किछि शॉर्ट क्वेश्चन आंसर डिस्कशन करिवा जहाँकि परीक्षा पई इम्पोर्टेंट एवं ताहा एमआईएल संस्कृत आधारित अटे। तेले एमआईएल आजिर अध्याय रे एमआईएल संस्कृत सेकेंड ईयर बोर्ड एग्जामिनेशन पई किछि शॉर्ट क्वेश्चंस डिस्कशन करिया। आम जानिछे हमर शॉर्ट क्वेश्चन 2 मार्क आधारित प्रोज रु 4टी पडिबो तादरु हमको अटेंड करिवार अछि एवं पोएट्री मध्ये 4टी पडिबो तादरु हमको अटेंड करिवार अछि 2-2टी। ताले आम जानिछे प्रोज रे हमर 3 गोटी विषय ए 80 मार्क एग्जाम बोर्ड एग्जाम पई रहिछि। ता हेछि कपोतलब्ध कथा, तापरे रामतपोवन अभिगमनम एवं तापरे गुणी गुणहीन विवेक। तबे प्रथमे आमे हमर कपोतलब्ध कथार ही डिस्कशन करिवा। कपोतलब्ध कथारु जदि आमे किछि सिलेक्शन क्वेश्चन को देखिबा ताले कथम शकुनी लब्धकः जीविका निर्वाहम अकरत बा अन्य प्रकारे सेही प्रश्न पचरा जाई परिबो। व्याधः कीदृशः आसीत् सह कथम जीविका निर्वाहम करोति स्म। तबे एहर आंसर आमे जानिछे जे कस्मिंश्चित् घनारण्ये एकः शकुनिलुब्धकः प्रतिवसति स्म। सः रुक्ष्यः पापश्च सः पतंगान् हत्वा वा असौ पतंगान् हत्वा तेषां विक्रयं कृत्वा जीविका निर्वाहं करोति स्म। यही यार प्रश्न उत्तर हेबो। ता परवर्ती प्रश्न जदि देखिबा ताले बात संभ्रमेण किं किम अभूत् बा बात संभ्रमस्य प्रभाव कीदृश आसीत्। ताले ए प्रश्न रे आमे देखिबा बने कदा बात संभ्रमेण आकाशं मेघाच्छन्नम् अभवत्, वृक्षाः उत्पाटिताः, धारापातेन वसुंधरा क्षणेन सलिलपूर्णा अभूत्, मृगाः सिंहाः वराः च सर्वे भयार्ताः क्षुधार्ता इतस्तत भ्रमन्ति स्म। तत्सहित पुणे अछि एकः व्याधः रजनीं यापयितुं वृक्षम् आश्रितवान्। तापरे यदि देखा जाए परवर्ती प्रश्न कथम कपोति आत्मानं कृतकृत्यम् अमन्यत। कथम कपोति आत्मानं कृतकृत्यम् अमन्यत अर्थात कपोति निजको किभଳି कृतकृत्य मने कला। कपोति कौचे कपोति व्याधेन पिंजराबद्ध आसीत्। तदा सा विलपतः स्वस्वामिनः वचनम् अशृणोत्। भर्तारं दुःखितं ज्ञात्वा कपोति अपि भृशं दुःखिता, परन्तु भर्तुः प्रीतिं विलोक्य सा आत्मानं कृतकृत्यम् अमन्यत। अन्य प्रश्न कपोतस्य चिंतायाः कारणं किम् आसीत्। कपोतर चिंतार कारण कौन थिला। यदा वात संभ्रम अभवत् तदा तस्य भार्या प्रातः चरितुं गतापि न निवर्तत, रजनी वृद्धिं गता। अतः कपोतः कपोत्या अनागत विषय चिंतिता आसीत्। तापरे कथम व्याधः आत्मानं धिक्कृतवान्। व्याध कथम आत्मानं धिक्कृतवान् ये प्रश्न अतिथि संस्काराय कपोतः यदा अग्निमध्यं प्रविष्टः तद्दृष्ट्वा व्याध आत्मानं धिक्कृतवान्। मया किं तेन कथितं, मया किम् इदं न कृतं, नृशंसस्य मम घोर अधर्म भविष्यति। जतः कपोतः स्वत्यागेन मम कृते आदर्श भवति। परवर्ती प्रश्न मुक्ता कपोति किम अकरत्। यदा
कपोति मुक्त तदा स किम् अकरोत्? एर उत्तर मुक्त्यनन्तरं कपोति भर्तारं संस्मृत्य रुदति शोकमूर्छिता आसीत् बहुधा करुणं विलप्य सा अत्यन्तं दुःखिता अभूत् तदनन्तरं सा शोकेन संदिग्धं हुतासनं प्रविवेश। परवर्ती प्रश्न कपोति कपोतं किम् उक्तवती? कपोति कपोतम् उक्तवती हे कान्त शकुनिलुब्धक अद्य तव वासं समाश्रितः सः क्षुधार्त शीतार्तश्च तस्य यथाशक्ति सत्कारं कुरु। परवर्ती प्रश्न कथं व्याधः प्रकृतिस्थः संजातः? शीतार्तस्य व्याधस्य हिमत्राणार्थं कपोतः भूतले पर्णानि आस्तिर्ज्यवान् तदनन्तर कर्मारगृहात् अग्निं गृहीत्वा आगमत् आस्तीर्णेषु शुष्केषु पत्रेषु अग्निं योजयामास। तदनन्तरम् अकुतभय व्याधः आत्मानं तापयित्वा प्रकृतिस्थः संजातः। परवर्ती प्रश्न कथं कपोति स्वर्गं गतवती? कथं कपोति स्वर्गं गतवती? व्याधकवलात् मुक्त्यनन्तरं कपोति यदा भर्तारं संस्मृत्य रुदति शोकमूर्छिता आसीत् बहुधा करुणं विलप्य भृशं दुःखिता आसीत् अनन्तरं सा संदिग्धं हुतासनं प्रविवेश। सा पतिं विमानोपरि दृष्टवती पुण्यकीर्तयः तं पूजयन्ति अनेन प्रकारेण कपोति अपि स्वर्गं गतवती। शेष प्रश्न व्याध कथं स्वर्गं प्राप्तवान्? यदा व्याधः तौ कपोत दंपती दृष्ट्वा सद्गतिं प्राप्तुम् अचिन्तयत् वा यदा शकुनिलुब्धकः कपोत दंपतेः मृत्युं तस्य अतिथि सत्कारार्थं मृत्युं दृष्ट्वा स्वस्य सद्गति प्राप्तुम् ऐच्छत् तदा स्वजीवनं त्यक्तुं कृतनिश्चयः व्याधः स्वापदसङ्कुलं वनं प्राविशत्। वने महता पवनेन वृक्षाणां संघर्षात् जुगान्ताग्नितुल्यः अग्निः तद्वनं ददाह। सः तदा अग्निं प्रविष्ट नष्टपापः परां सिद्धिं प्राप्तवान्। परवर्ती विषय राम तपोवनाभिगमनम्। एठारे प्रथम प्रश्न विश्वामित्र यज्ञ काले विघ्न विषय दशरथं किम् अवदत्? महाराज वयं लोकहितार्थं यज्ञं कुर्मः परन्तु केचन राक्षसाः यज्ञे विघ्नम् उत्पादयन्ति। राक्षसी ताटका तस्याः द्वौ पुत्रौ मारीचो सुबाहु च अस्माकं यज्ञस्य समीपम् आगत्य अस्मान् पीडयन्ति। यज्ञ समाप्ति समये यज्ञवेदिकायां मृतजीवानां रक्तमांसादिकं क्षिप्त्वा यज्ञं नाशयन्ति च। परवर्ती प्रश्न रामलक्ष्मणाभ्यां सह विश्वामित्रस्य प्रथम दर्शन प्रकारं वर्णयत। विश्वामित्र महर्षेः अस्मत् सर्वेषां पूज्य इति यदा दशरथेन कथितं तदा रामलक्ष्मणौ महर्षे अभिवादय इति तस्मै मानवजातं तदा मानवचनं निवेदितवन्तौ। महर्षि विश्वामित्र विजयी भव इति आशीर्वाचनं प्रदाय प्रसन्न तम अदर्शयत्। तापरे परवर्ती प्रश्न विश्वामित्रः दशरथाय स्वस्य
आगमनस्य किं कारणं न्यवेदयत् विश्वामित्रस्य अयोध्या आगमनस्य कारणं किम् आसीत्? हे राजन्, विश्वामित्र अयोध्याम् आगत्य दशरथ सम्मुखे उपस्थापितवान् यत् हे राजन्, वयं ऋषयः लोकहितार्थं यज्ञं कुर्मः, परन्तु केचन राक्षसाः यज्ञे विघ्नम् उत्पादयन्ति। ते सन्ति ताटका नाम्नी राक्षसी, तस्याः द्वौ पुत्रौ मारीचु सुबाहु च। ते तेषां राक्षससंहारार्थम् अस्माकं यज्ञरक्षार्थं च तौ पुत्रौ, तव पुत्रौ वा भवतः पुत्रौ रामं लक्ष्मणं च मया सह प्रेषयतु इति। परवर्ती प्रश्न, दशरथ कथं चिंताकुल बभूव? यदा विश्वामित्र राक्षस संहारार्थं तेषां यज्ञरक्षणार्थं वा मुनीनां यज्ञरक्षणार्थं रामलक्ष्मणौ तेन सह नेतुं दशरथं प्रार्थितवान्, तदा विश्वामित्रः अनेन प्रकारेण दशरथम् उक्तवान् यत् राजन्, असाधारण राक्षसयोः सुबाहु मारीचयोः वधं कर्तुं केवलं राम एव समर्थः। चतुरंगबलेन भवतः आगमनं सर्वथा मया नापेक्षितम्। यदि संभवः भवति रामलक्ष्मणौ वनं प्रेषयितुं भवान् अनिच्छुक, तर्हि गमनाय माम् अनुमतिं ददातु, मह्यम् अनुमतिं ददातु। एतत् श्रुत्वा दशरथ चिन्ताकुल अभवत्। अर्थात् विश्वामित्रस्य अनेन प्रकारेण क्रोधपरिपूर्ण वचनं श्रुत्वा दशरथ चिन्तितवान्। वसिष्ठ विश्वामित्रस्य सामर्थ्य विषये दशरथ समीपे किम् उक्तवान्? महाराज, एष विश्वामित्रः न साधारण, स्वयं क्षत्रियकुले जातः अपि स्वप्रयत्नेन ब्रह्मर्षिपदं प्राप्तवान्। त्रिशङ्कु महाराजं सदेहं स्वर्गं प्रति प्रेषितवान्। एतस्य सामर्थ्यम् अपरिमितम्। असौ शस्त्रशास्त्रयोः पारङ्गतः, अतः वनगमनेन विश्वामित्रेण सह रामलक्ष्मणयोः वनगमनेन महान् लाभ एव भविष्यति। एभଳି रामतपोवनगमनम्र संक्षिप्त प्रश्नोत्तर आलोचना परे परवर्ती विषय गुणीगुणहीन विवेक। गुणीगुणहीन विवेक प्रथम प्रश्न, शिष्यः साग्रहं गुरवे किं निवेदितवान्? शिष्यः साग्रहं गुरवे किं निवेदितवान्? एकदा यदा गुरुशिष्यौ तीर्थाटनं कुर्वन्तौ अन्धेरनगरी नामकं स्थानं सम्प्राप्तौ, तदा भोजनसामग्रीं क्रेतुम् आपणं गतेन शिष्येन दृष्टं यत् शाकं तथा मिष्टान्नं समानमूल्येन उपलभ्यते। एतद् दृष्ट्वा प्रसन्नचित्तः शिष्यः अग्रे प्रवासं परित्यज्य अस्मिन्नेव नगरे स्थायीरूपेण निवासः कर्तव्यः इति गुरवे साग्रहं निवेदितवान्। परवर्ती प्रश्न, किमर्थं गृहनिर्माणकर्ता देहदण्डेन दण्डितः? एकदा यदा अन्धेरनगर्याम् आरब्धनिर्माणस्य गृहस्य भित्तिः सहसा धराशायिनी अभूत्, तदा तस्य अधस्तात् कापि अजा पञ्चत्वं गता। अजास्वामी राज्ञः पुरतः अभियोगम् उपस्थापितवान्।
राजा गृहकर्तारम् अजयः मृत्युकारणम् इति मन्यमानः चिन्तयित्वा स्थिरीकृत्य तं मृत्युदंडेन दंडितवान्। परवर्ती प्रश्न, कथं जलप्रदत्त श्रमिकः मृत्युदंडेन दंडितः? यदा अंधेरा नगर्यां राजा अजयः मृत्युकारणं लेपकार इति निर्धारितवान्, गृहस्वामी मतेन निर्धारितवान्। तदा लेपकारः तत्र आगत्य सगद्गदं प्रार्थितवान्, नैष मम दोष, परन्तु जलप्रदातुः श्रमिकस्य, जेन अधिकं जलं प्रदत्तं, जेन पङ्कः तरलतर जातः इति, तस्मात् भीतिः दुर्बला जाता। एतत् लेपकारस्य मुखात् श्रुत्वा राजा जलप्रदातु श्रमिकं प्राणदण्डेन दण्डितवान्। किमर्थं रजुबन्धनयोग्य पुष्टग्रीव अनेतेभ्य इति निर्णीतम्? यदा अजयः मृत्युकारणं श्रमिकः इति स्थिरीकृत्य श्रमिकं बध्यस्थलीं नीतः, तदा श्रमिकग्रीवाय रजुबन्धनं बृहदाकारम् आसीत्। एतत् दृष्ट्वा तत्र स्थितेन महामन्त्रिणा उक्तं यत् एकस्य प्राणान्ते घटिते अन्यस्य कस्यापि प्राणः तु अस्माभिः अपहर्तव्यः इति। अतः तत्कारणात् कश्चित् पुष्टग्रीवः आनेतव्यः इति निर्धारितः। परवर्ती प्रश्न, कथं शिष्यः बद्धस्थानं नीतः? यदा रजुबन्धनयोग्य कोऽपि पुष्टग्रीवः आनेतव्य इति महामन्त्रिणा कर्मचारिणां सम्मुखे स्थिरीकृतः वा उक्तः, तदा अन्वेषणकार्ये नियुक्तैः राजपुरुषैः जेन मार्गेण गताः वा गतवन्तः, तदा संयोगवशात् तेन मार्गेण गच्छन्तौ गुरुशिष्यौ दृष्ट्वा शिष्यं बद्धस्थानं नीतवन्तः, राजपुरुषैः नीतः वा राजपुरुषाः नीतवन्तः। परवर्ती इंपोर्टेंट प्रश्न, कथं राजा स्वयं बद्धस्य इच्छुकः अभवत्? यदा शिष्यः गुरुस्थाने बद्धार्थं नीतः, तदा गुरुः बद्धस्थाने, तदा गुरुणा प्रोक्तं वा गुरुः प्रोक्तवान्, अस्मिन् मुहूर्ते बद्धस्थाने जो नाम प्राणैः वियुज्येत सः आगामिनि जन्मनि चक्रवर्ती सम्राट भविष्यति इति। एतत् श्रुत्वा वा गुरुमुखात् एतत् श्रुत्वा राजा लोभाविष्टः अभवत्। अतः राजा स्वयं बद्धस्य इच्छुक आसीत्। एथिला आमर एमएल संस्कृत 2025 बोर्ड एग्जामिनेशन पाई आमर गद्य भागस्थ व प्रोज जो तीनोटी निर्धारित विषय अछि ता भितरु किछि सिलेक्शन शॉर्ट क्वेश्चन आंसर्स। परवर्ती एपिसोड रे आमे पद्य भागस्थ सिलेक्टिव क्वेश्चंस रो आंसर आलोचना करिवा, सिलेक्टिव क्वेश्चन आंसर। तेमकरी एही आलोचना तुम परीक्षा उपयोगी माने करी एही चैनल तरफरु उपस्थापित करागला। यह यथार्थता
को उचित मने करी परीक्षा पई प्रस्तुति हेला बेले तुमने तुमମାନଙ୍କ बंधुମାନଙ୍କୁ ମଧ୍ୟ ଏହାକୁ ସେୟାର କରିବାକୁ ଭୁଲିବ ନାହିଁ। ଏହି ଚ୍ୟାନେଲ ତରଫରୁ आशा और विश्वास तुमने ଏହାକୁ ଫଲୋ ଅପ୍ କରି ବା ଏହାର फायदा नहीं निश्चित परीक्षा रे कृतकार्य हेब। धन्यवाद।